सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपध्रुं मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिन्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्दविग्रहो नल्पनाशनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंस्तुतः परमेश्वरः सृष्टजङ्घः सृष्टजानुः सृष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरो जिष्णुग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृतृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयत्वं स्वीकृतपूर्णस्वपालकः अनुकूलोक्षयोपायो नपायो वीरपारगः अक्षरः पुरुषो लोकनाथस्त्रक्षः प्रभुदृढः अष्टाङ्गयोगफलभुः सत्यसन्धः पुरुषकृतः श्मशानस्थाननिलयप्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृपूर्णं जनोध्वजः योगिनी वृन्दवन्द्यश्री शत्रुघ्नोऽनन्तविक्रमः
पश्यतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयं त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठे नरः ऐहिकामुष्मिकांसोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिवित्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयित्वा समाहितः सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः। इति श्रीहनुमत्सहस्रनामस्तोत्रम्। श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्। ऋषयोऽचुः सर्वशास्त्रार्थतत्त्वज्ञः सर्वलोकोपकारः